रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तबेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं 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 हंसहंसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तबेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम्
इं इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं सावधानं सकलदिशयसं रामदूतं नमामि। हं हंसरूपं स्फुटविकटमुखं सूक्ष्मावतारम् हं अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं हंसं सकलदिशयसं रामदूतं नमामि। रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं राजयोगं सकलशुभनिधिं सप्तबेतालभेद्यम् रं राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं खड्गहस्तं विषज्वरहरणं वेदाङ्गदीपम् खं खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं कल्पवृक्षं मणिमयमकुटं मायास्वरूपम् कं कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं सावधानं सकलदिशयसं रामदूतं नमामि। हं हंसरूपं स्फुटविकटमुखं सूक्ष्मावतारम् हं अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम्
हं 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालम् हं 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 हंसहंसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तबेतालभेद्यम् रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपम् खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपम् कं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालम् हं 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 हंसहंसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तबेतालभेद्यम् रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं
खं खं खड्गहस्तं विषज्वरहरणं वेदाङ्गदीपम् खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं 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 कल्पवृक्षं मणिमयमकुटं माया स्वरूपम् कं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं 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 सावधानं सकलदिशयसं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं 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 हंसं सकलदिशयसं रामदूतं नमामि